नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुद्नाळ। निर्वाचन आयोगेन असम केरला पुदुचेरी तमिलनाडु राज्येषु एकचरणस्य विधानसभा निर्वाचनस्य घोषणा कृता। पश्चिमबंग प्रदेशे तु द्वयोः चरणयोः निर्वाचनं भविष्यति इति। ह्यः नवदिल्ल्यां पञ्चराज्येभ्यः केन्द्रशासितप्रदेशाय च निर्वाचन कार्यक्रमस्य घोषणा कुर्वन् मुख्य निर्वाचन आयुक्तः ज्ञानेश कुमारः अवदत् यत् आसाम केरला पुदुचेरी राज्येषु एप्रिल मासस्य 9 दिनाङ्के मतदानं भविष्यति। तमिलनाडु राज्ये एप्रिल मासस्य 23 दिनाङ्के मतदानं भविष्यति। पश्चिमबंग प्रदेशे अग्रिममासे 23, 29 दिनाङ्के च मतदानं भविष्यति। चतुर्णां राज्यानाम् एकस्य केन्द्रशासितप्रदेशस्य च मतानां गणना मे मासस्य 4 दिनाङ्के भविष्यति। श्रीकुमारः अवदत् यत् निर्वाचन कार्यक्रमस्य घोषणया एतेषु राज्येषु केन्द्रशासितप्रदेशे च तत्क्षणप्रभावेन आदर्श आचारसंहिता प्रवर्तिता अस्ति। केन्द्रीय पेट्रोलियम प्राकृतिक गैस मंत्रालयः पाइन नेचुरल गैस PNG एवं लिक्विफाइड पेट्रोलियम गैस LPG इत्येतयोः सम्पर्कयुक्तान् गृहान् तत्क्षणप्रभावेन स्वकीयं LPG सम्पर्कं समर्पयितुं निर्दिष्टवान्। अत्रान्तरे भारतस्य कूटनीतिक प्रयासानाम् अनन्तरम् ईरान देशः भारतीय ध्वजयुतं 2 LPG वाहकं नौकायाने होर्मुज जलसन्धिमार्गेण गन्तुं प्रददात्। नौवहन मंत्रालयस्य विशेष सचिवः राजेश कुमार सिंह अवदत् यत् अधुना नौकायाने गुजरातस्य मुन्द्रा कंदला नौकाश्रययोः गच्छन्ति। नेपाल देशे परह्यः रात्रौ गोरेखा मण्डले लघु बस यान दुर्घटनायां 7 भारतीयाः मृताः, अन्ये च नैके व्रणिताः। आरक्षकानुसार विद्युत लघु बस याने 16 जनाः आसन्, यस्मिन् 14 भारतीय तीर्थयात्रिणः मानकामना देवालयात् प्रत्यागताः आसन्। यदा शाहिद लखन ग्रामीण नगरपालिकायाः पङ्क्तौ यानं मार्गात् व्यतिक्रमम् अभवत्, वाहनं पर्वतस्य पार्श्वे प्रायः 200 मीटर् अधः पतितम्। दुर्घटनायां 7 भारतीयाः नागरिकाः घटनास्थले एव मृताः इति आरक्षकाः सूचितवन्तः। मृतेषु 2 महिले 5 पुरुषाः च आसन्, ये पूजायै मन्दिरे गताः आसन्। अन्ये 7 यात्रिणः व्रणिताः, रक्षिताः च। केन्द्रीय माध्यमिक शिक्षा परिषद CBSE इत्यनेन पश्चिमेष्यायाम् अद्यारभ्य अग्रिममासस्य 10 दिनाङ्कपर्यन्तं 12शी कक्षायाः परीक्षाः निरस्तीकृता। पूर्वं स्थगिताः परीक्षाः अपि निरस्ताः भविष्यन्ति इति CBSE इत्यनेन उक्तम्। पश्चिम एशियायाः क्षेत्रे 12शी कक्षायाः अभ्यर्थिनां कृते परिणाम घोषणायाः पद्धतिः यथाकाले पृथक् अधिसूचितः भविष्यति इति अपि सूचितम्। संयुक्त अरब अमीरात देशः ईरान देशस्य स्थानानां विरुद्धं प्रक्षेपास्त्राणां प्रहारार्थं स्वक्षेत्रस्य उपयोगाय अनुमतिं दत्तवान् इति ईरान देशस्य आरोपानन्तरं गल्फ क्षेत्रे विवादः वर्धितः अस्ति। कझाकस्तान देशस्य जनाः नूतन संविधानस्य विषये जनमतसंग्रहाय मतदानं कुर्वन्तः सन्ति, येन मध्य एशियायाः बृहत्तमे देशे राष्ट्रपतिः कासिम जोमार्ट टोकायेव इत्यस्य अधिकारं सुदृढं भविष्यति। भारत ऋतु विभागेन दिल्ली, चंडीगढ़, हरियाणा, पंजाब, उत्तर प्रदेश, उत्तराखंड, जम्मू कश्मीर इत्येतेषु प्रदेशेषु वृष्ट्याः, ओलावृष्ट्या सह गर्जनस्य नारङ्गवर्णीया पूर्वसूचना प्रदत्ता अस्ति। अरुणाचल प्रदेशस्य, असम राज्यस्य, मेघालयस्य च पृथक् पृथक् स्थानेषु अपि प्रचण्ड वृष्टिः भविष्यति इति ऋतुविभागेन पूर्वानुमानितम्।
अत्रान्तरे विभागेन उक्तं यत् गुरुवासरपर्यन्तं जम्मू कश्मीर लदाख हिमाचल प्रदेश उत्तराखण्ड राज्येषु विद्युद्योतनेन सह वृष्टेः संभावना अस्ति। केरल माहे नागालैंड मणिपुर मिजोरम त्रिपुरा इत्येतेषु प्रदेशेषु अपि एतादृशेः स्थितेः अपेक्षा अस्ति। IMD इत्यनेन उक्तं यत् अस्मिन् दिने विदर्भस्य उपरि उष्णतरङ्गस्य स्थितिः अपेक्षिता अस्ति।